ॐ नमो भगवते वासुदेवाय पीताम्बरं करविराजित चक्र शङ्ख कौमोदकी सरसिजम् करुणा समुद्रम् राधासहायम् अतिसुन्दर हृदि भावयामि श्रीगुरुवायुरप्पाशरणम् ॐ नमो भगवते वासुदेवाय अथ षष्ठ स्कन्धे चतुर्दशोऽध्याय परीक्षितुवाच रजस्तमस्वभावस्य ब्रह्मन् वृत्रस्य पाप्मना नारायणे भगवति कथमासे दृढामते देवानाम् शुद्ध सत्त्वानाम् ऋषीणाम् चामनात्मनाम् भक्तिर्मुकुन्दचरणे न प्रायेणोपजायते रजोभिः सम सङ्ख्यादा पार्थिवैरिह जन्तव तेषाम् ये केचने हन्ते श्रेयो वै मनुजादय प्रायो मुमुक्षवस्तेषाम् केचनैव द्विजोत्तम मुमुक्षूणाम् सहस्रेषु कश्चिन्मुच्चेद सिद्ध्यति मुक्तानामपि सिद्धानाम् नारायणपरायण सुदुर्लभ प्रचन्दात्मा कोटिष्वपि महामुने वृत्रस्तु स कथम् पाप सर्वलोकोपतापन इत्थम् दृढमति कृष्ण आसीत् सङ्ग्राम उल्बणे अत्र नः संशयो भूयान् श्रोतुम् कौतूहलम् प्रभो यः पौरुषेण समरे सहस्राक्षमदोषयत् सूत उवाच परीक्षितोतसम्प्रश्नम् भगवान् बादरायणि श्रद्धदानस्य प्रतिनन्द्यवजोऽब्रवीत् श्रीशुक उवाच शृणुषु अवहिदो राजन् इतिहासमिमम् यथा श्रुतं द्वैपायनमुख नारदा देवलादपि आसीद्राजा सार्वभौमशूरसेनेषु वैनृप चित्रकेतुरुधिख्यातो यस्यासीत् कामधुग्मही तस्य भार्या सहस्राणाम् सहस्राणि दशाभवन् सान्तानिकश्चाभिनृपो नलेभेदासु सन्ततिम् रूपौदार्यवयोजन्म विद्यैश्वर्यश्रेयादिभिः सम्पन्नस्य गुणैः सर्वैश्चिन्तावन्ध्यापदेरभूत् न तस्य सम्पदः सर्वा महिष्यो वामलोचनाः सार्वभौमस्य भूश्चेयमभवत्प्रीतिहेतवा तस्येकदा तु भवनमङ्गिरा भगवान् ऋषित्वा विधिवत् प्रत्युत्थानार्हणादिमे कृदादित्यमुपासेद सुखासेनम् समाहिता महर्षिस्तमुपासेनम् प्रश्रयावनदं क्षितौ प्रतिपूज्य महाराजा समाभाषेदमब्रवीत् अङ्गिरा उवाच अपि तेनामयम् सुस्ते प्रकृतीनाम् तथात्मना यथा प्रकृतिभिर्गुप्त पुमान् राजापि सप्तभि आत्मानम् प्रकृतिश्व निधाय श्रेय आप्नुयात् राज्ञा तथा प्रकृतयो नरदेवाहिदाथया देवा हि दाधया प्रजामात्या भृत्या मन्त्रिणा पौराजानपदा भूपा भूबा वचवर्तिना यस्यात्मा सर्वे तद्वशगा इमे सपाला यच्छन्ति सर्वे बलिमदन्त्रिताः आत्मन प्रीयतेनात्मा परदस्वत एव वा लक्ष्ये लब्धगामम् त्वाम् चिन्तया शबलम् मुखम् एवं विकल्पितो राजन् विदुषा मुनिनाभि स प्रश्रयावनदोऽभ्याः प्रजाकामस्तदो मुनिम् चित्रकेतुरुवाच भगवन् किं न विदिदम् तपो ज्ञानसमाधिभि योगिनां दोस्तपा बहिरन्दशरीरिषु तदाभिप्रच्छदो ब्रूया ब्रह्मन्नात्मनि चिन्तितम् भवतो विदुषश्चाभि चोचितज्ञया लोकपालैरभिप्रार्थ्या साम्राज्यैश्वर्यसम्पदा नन्दयन्त्यप्रजम् माम् क्षुत्रकाममिवापरे ततः पाहि महाभाग पूर्वैः सह गतम् तम यथातरे मधुस्तारं प्रजया तद्विधेहिनः श्रीशुक उवाच इत्यार्थितः स भगवान् कृपालुब्रह्मणः सुधापयित्वा त्वाष्ट्रं त्वाष्ट्रम् त्वष्टारमजयद्विभो ज्येष्ठा श्रेष्ठा च या राज्ञो महिषीणाम् च भारत नाम्ना कृतद्युदिस्तस्य यज्ञोच्चिष्टमदा अथाह नृपदिम् राजन् भविदैस्तवात्मजा हर्षचोगप्रदस्तुभ्यमिति ब्रह्मसुतोययौ साभितत्प्राशनादेवाचित्रकेतोरधारयत् गर्भम् कृदद्युदुर्देवी कृत्तिकाग्नेरिवात्मजम् तस्यानुदिनम् गर्भ शुक्लपक्ष इवोडुपा ववृते शूरसेने च तेजसाशनके नृपा अथ काल उपावृत्ते कुमारः समजायत जनयन् शूरसेनाम् शृण्वताम् परमाम् मुदम् हृष्टो राजा कुमारस्य स्नादः शुचिरलङ्कृता विप्रै कारयामास जातकम् तेभ्यो हिरण्यम् जजदम् वासाम् स्याभरणानि च ग्रामान् हयान् गजान् प्राद धेनूनामर्बुदानि ववर्षकाममन्येषाम् पर्जन्य इव देहिना धन्यम् यशस्य कुमारस्य महामनाः कृच्छ्रलब्धे ध राजर्षेस्तनयेऽनुदिनम् पितो यथा निःस्वस्य कृच्छ्राप्ने धने स्नेहोन्न वर्धत मातुस्त्वदितराम् पुत्रे स्नेहो मोहसमुद्भव कृदद्युदेसपत्नीनाम् प्रजाकामज्वरोऽभवत् चित्रकेदोरतिप्रीतिर्यथादारेव प्रजाव न तथान्येषु सञ्ज्ञे बालम् लाळयतोऽन्यहम् तापर्यतवन्यात्मानम् गर्हयन्त्योऽभ्यसूयया आनपत्येन दुःखेन राज्ञोऽनादरणेन च धिग प्रजा पत्युश्चागृहसम्मताम् सुप्रजाभि सपत्नीभिर्दासीमिव तिरस्कृताम् दासीनां दासी को नु सन्ताप स्वामिनः परिचर्यया अभीक्ष्णम् लब्धमानानाम् दास्या दासीव दुर्भगाः एवम् सन्दह्यमानानाम् सपत्न्या पुत्रसम्पदा राज्ञोऽसम्मतवृत्तीनाम् विद्वेषो बलवानभूत् अभूत् विद्वेष नष्टमदयस्त्रियो दारुण चेतसा गरम् दुर्मर्षा नृपतिम् प्रति कृतद्युरजानन्दी सपत्नीनामघम् महत् सुप्त एवेदि सञ्जिन्त्य निरीक्ष्य बालमुपधार्य मनीषिणि पुत्रमानय मे भद्रे इति धात्रीमचोदयत् सा शयानमुपव्रज्य दृष्ट्वा चोतारलोचनम् प्राणेन्द्रियात्मभिस्त्यक्तम् हतास्मीत्यपदद्भुमे तस्यास्तदाकर्ण्यभृजादुरम् स्वरम् क्रन्द्याकराभ्यामुर उच्चगैरवी प्रविश्य राज्ञी त्वरयात्मजान्तिकम् ददर्श बालम् सहसाम्प्रतम् सुतम् पपाद भूमौ परिवृद्धयाशुजा मुमोह बिभ्रष्टशिरोहाम्बरा ततो नृपान्तपुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम् आगत्य तुल्यव्यसना सुदुःखिता स्थाव्यलेगं रुरुदुकृदागसा श्रुत्वामृतम् पुत्रमलक्षितान्तगम् विनष्ट स्खलन् पथे स्नेहानुबन्धेदि दयाशुजा भृशम् विमूर्च्छितोऽनुप्रगृर्दुजैव्रत पपाद सपादमूले स पादमूले व्रदस्य विस्रस्तशिरोरुहाम्बर दीर्घम् श्वसन् बाष्पकलोपरोधतो निरुन्धकण्ठो न शशागभाषितुम् पदिम् निरीक्षो ऋषुजार्पितम् तदा मृदं च बालं सुधमेकसन्ततिम् जनस्य राज्ञीप्रकृतेश्च हृद्रुजम् सती दधानाभिलावचित्रथा सनद्वयम् कुङ्कुमगन्धमण्डितम् निषिञ्जति साञ्जनबाष्पबिन्दुभि विकीर्य केशान्विकलस्रज सुदम् शुशोचित्रम् कुरीव सुस्वरम् अहो विदादस्त्वमदेव बालिशो यस्त्वात्मसृष्ट्यप्रतिरूपमीहसे परेऽनुजीवत्यपरस्य यामृतिर्विपर्ययश्चेत्त्वमसि द्रुवः परा नहि क्रमश्चेरिह मृत्युजन्मनोः शरीरिणामस्तु तदात्मकर्मभिः यः स्नेहपाशो निजसर्गवृद्धये स्वयम् कृतस्थे तमिमम् विवृश्यसि त्वम् तादनार्हसि माम् कृपणामनाथाम् त्यक्तुम् विचक्षुपितरम् तव शोकतप्तम् अञ्जस्तरेम भवदा प्रजतुस्तरम् यद्वान्दम् या न याह्यकरुणेन यमेन दूरम् उत्तिष्ठताद त इमे शिशवो वयस्यास्त्वामाह्वयन्ति नृपनन्दन संविहर्तुम् सुप्तश्चिरम् ह्यशनया च भवान् परीतो भुङ्क्षस्तनम् पिबसुजो हरनस्वकानाम् नाहम् तनूज ददृशे हद मङ्गला ते मुग्धस्मिदम् किम् वागदोऽस्य पुनरन्वयमन्यलोकम् नीदोघृणेन न शृणोमि कलागिरस्ते श्रीशुग उवाच विलपन्त्यामृतम् पुत्रमिति चित्रविलापने चित्रके दुर्भृशम् तप्तो मुक्तकण्ठो तयोर्विलपदो सर्वे दम्पत्योस्तदनुव्रताः रुरुदुस्मनरा नार्य सर्वमासीदचेतनम् एवम् कश्मलमापन्नम् नष्टसंज्ञमनायकम् नारद हरि ओम् तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् षष्ठस्कन्धे चित्रकेतुविलापो नाम चतुर्दशोऽध्याय सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्द गोविन्द श्रीहरे नमः